मुनित्रय प्रार्थना। येनाक्षरसमां नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां लोपादि प्रकरणम् आरभ्यते वित् 6164 सूत्रम्। धात्वादेः सः सः, धात्वादेः सः सः। धातोः आदेः सकारस्य स्थाने सकारादेशो भवति। धातुपाठे धातुपाठः उपदेशः इति उच्यते। उपदेशे केचन सकारान्ताः उपदिष्टाः, सकारान्ताः धातवः। एतेन सूत्रेण उच्यते यस्मिन् सकारः आदेः भवति सूत्रपाठे तत्र सकारादेशः कर्तव्यः इति। उदाहरणं सः मर्षणे, मर्षणं नाम सहनम्। अत्र सः इति आदौ सकारः वर्तते, साक्षात् प्रयोगे सकारः आदेशविधानं। सहते इति रूपं। षिच क्षरणे, चरणं नाम बिन्दुबिन्दुशः पतनं, जलस्य वा द्रवस्य वा। सकारः आदे वर्तते, सकारस्य सकारादेशः सिच इति। अत्र शो मुचादीनाम् इति 7159 सूत्रेण अत्र नुमागमो भवति, सिञ्च इति भवति, सिञ्चति इति लट्रूपं भवति। देन् धातुग्रहणं किमर्थं कृतं? धात्वादेः सकारस्य सकारादेशः इत्युक्तं। शब्दानाम् आदेः यस्य सकारो भवति तत्र आदेशः न भवत्येव। उदाहरणं 16 इति संख्यां वक्तुं 16 इति शब्दः सकारादिः, तत्र आदेशः न भवति। षोडन् तदपि 16 इति एव अर्थः, अत्रापि आदेशो न भवति। षण्डः, षण्डो नाम वृषभः, समूहः, नपुंसकः इत्यादि अर्थाः वर्तन्ते। अत्रापि सकारः वर्तते आदौ, तस्य आदेशः न भवति। देन् आदेः सकारस्य उक्तं। किमर्थम् एतदुक्तं? तस्य आदौ न भवति, धातुपाठे आदौ न भवति। द्वितीयाक्षरं वा तृतीयाक्षरं वा यदि भवति तत्र आदेशः न भवति। उदाहरणं कष इति धातुपाठे वर्तते। कष हिंसार्थः, तस्य सकारः
द्वितीयाक्षरं तस्य आदेशो न भवति कषति इति रूपं भवति लषकान्तौ डिज़ैरस् अत्रापि सकारस्य आदेशो न भवति लषति कृषति कृषविलेखने इति धातुः तत्रापि आदेशो न भवति कृषति इति रूपं देन् अत्र आदेशप्रत्यययोः इति पूर्वम् उक्तम् अत्र सकारस्य व्यवस्थार्थं सादयो धातवः केचित् उपदिष्टाः ते के इति उक्ते यथा पठ्यन्ते धातुपाठे तथा अथवा तस्य लक्षणमपि क्रियते सकारादौ उपदिष्ट धातूनाम् अत्र लक्षणं नाम शास्त्रवचनमपि क्रियते शास्त्रवचनम् एवं भवति अज्जिदन्त्यपराः सादयः सोपदेशाः स्मि स्विदि स्वादि स्वञ्जि स्वपितयश्च सृपि सृजि स्त्रु स्त्या सेक सृ वर्ज्यम् एतानि वर्जयित्वा अत्र ते सर्वेपि सोपदेशाः तस्य आदेशत्वेन सकारो भवति नाम अत्र सकारात् परम् अच् भवेत् तस्मात् परं दन्त्याक्षरं भवेत् यद्यपि धातुपाठे सकारादित्वेन न पठ्यन्ते ते सकारादौ इति स्वीकर्तव्यं तस्य सकारादेः सकारस्य धात्वादेः सकारस्य सकारादेशः इति सूत्रं तत्र करणीयम् महाभाष्ये एकं वाक्यं वर्तते तद् वार्तिकेन स्वीक्रियते सुब्धातु ष्टिवु श्वष्कतीनां सत्वप्रतिषेधो वक्तव्यः अत्र सकारादेशो न भवति केषु सुब्धातुषु सुब्धातुर्नाम क्ययादि अन्ताः क्यज् क्यस् क्यै इत्यादि अन्ताः तेषां आदौ यत् सकारः वर्तते तस्य सकारादेशो न भवति षोडीयति इति उदाहरणं षण्डीयति षण्डमात्मनः इच्छति इति क्यच् प्रत्ययः षण्डीयति षोडीयति षण्डीयति इति सकारादौ वर्तन्ते एते सुब्धातवः तस्य आदेशो न भवति ष्ठिवु इति धातुर्वर्तते सकारादौ तत्रापि आदेशो न भवति ष्ठीवति ष्ठीवति नाम ही स्पिट्स् इत्यर्थः श्वस्कधातुः श्वष्कन्ति इति अत्र धात्वादेः सकारस्य सकारादेशः न प्राप्तः अत्र ष्ठिब् स्थिल इति ठकारसहित द्वौ धातौ स्तः एतौ द्वौ अपि ष्ठिव् इति परिवर्तयन्ति अतः तेष्ठीयते तेष्ठीयते इति रूपद्वयं भवति अत्र झवर्णसहितस्य धवर्णसहितस्य धात्वादिसकारः सकारेण परिवर्तयति नेक्स्ट सूत्रम् नो नः धात्वादेः इति अनुवर्तते
धातोः आदेः नकारस्य नकारादेशो भवति। तठढढ नकारस्य तथदथन नकारादेशो भवति। उदाहरणं नीङ् प्रापणे इति धातुः, धात्वादेः नकारो वर्तते, नकारस्य नकारादेशः नयति। नम प्रह्रस्वे नमति। षः नः बन्धने, तत्रापि नकारस्य नकारादेशः नह्यति। अत्र नोनः इति धात्वादेः नकारस्यैव नकारादेशो भवति। आदौ नास्ति, द्वितीयाक्षरं वा तृतीयाक्षरं वा यदि भवति नकारः तस्य आदेशो न भवति। उदाहरणम् अण इति धातुः शब्दार्थः, अत्र अणति इति नकारस्य नकारादेशो न भवति। एवं यथा पूर्वं महाभाष्ये सुब्धातूनां न इष्यते इत्युक्तम्, एवमेव अत्रापि सुब्धातोः नकारस्य नकारादेशो न इच्छति, न इष्यते, न प्रयुज्यते इत्यर्थः। उदाहरणं नकारमिच्छति, नकारमिच्छति, नकारम् आत्मनः इच्छति, त्यजन्ते नकारीयति इति रूपं भवति, तत्र नकारस्य आदेशो न भवति। अत्र उपसर्गात् असमासे अपि नोपदेशस्य इति अष्टमाध्याये चतुर्थपादे चतुर्दश सूत्रे नत्वविधेः व्यवस्थार्थं नादयो धातवः केचिद् उपदिश्यन्ते, ते पुनः इति ते के इति वदामः। एवं पठ्यन्ते, लक्षणम् एवं क्रियते, सर्वे नादयो नोपदेशाः। धातुपाठे उपदेशे सर्वे नादयो नोपदेशाः। नृति नन्दी नर्दि नक्क नाटि नाधृ नाधृ वर्ज्यम्। एतानि नृति इति आरभ्य नृति नन्दी नर्दि नक्क नाटि नाथृ नाधृ इति अष्ट, एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त, सप्तधातूनां नकारेण उपदिष्टाः, ते नकारेण एव उपदिष्टाः। नौ लेट अस गो टू द नेक्स्ट सूत्र। लोपो व्योर्वलि, संधि विभागः क्रियते। लोपः व्योः वलि। लोपः मीन्स् लुप्यते इति लोपः। व्योः वकार यकारयोः इत्यर्थः। वलि वलादिषु परेषु इत्यर्थः। वल् इति प्रत्याहारः। तस्मिन् प्रत्याहारे के भवन्ति अक्षराणि? यकारं वर्जयित्वा सर्वे हलः वल् प्रत्याहारे भवन्ति। धात्वादेः सः सः इति 64 सूत्रात् धातोः इति अत्र अनुवर्तते। आदे च उपदेशे असिति इति सूत्रे उपदेशः इति पदम् अत्र अनुवर्तते। उपदेशो नाम धातुरेव। अत्र उपदेशः धातुरेव उद्दिष्टः। अस्मिन् सूत्रेपि तस्य धातुशब्दस्य अनुवृत्तिः इति केषाञ्चन मन्यमानस्य धातोः एव अयं वलिव्यलोपो विधीयते। धातुशब्दस्य पुनरनुवृत्तिः कृतः इति
धातोरेह अयं वलि व्यलोपो विधीयते इति कस्यचिद् इह भ्रान्तिर्भवेत् इति कृत्वा तत्र तां भ्रान्तिं निराकर्तुम् आह धातोरिति अनुवर्तमानं यद् तद् धात्वादेः इति पुनर्धातुग्रहणात् निवृत्तम्। तेन अत्र वृत्तौ धातोः अधातोश्च इति उक्तम्। धातोश्च अधातोश्च वकार यकारयोः वलिपरतः लोपो भवति इति वृत्तिः कृता। उदाहरणम् उच्यते धातोः वकारस्य लोपस्य उदाहरणम्। एवम् अत्र उदाहरणेषु धातोः वकारस्य लोपस्य उदाहरणानि, धातोः यकारस्य लोपस्य उदाहरणानि, एवमेव प्रत्यये वकारस्य यकारस्य वा लोप उदाहरणानि उच्यन्ते क्रमेण। प्रथमं धातोः वकारस्य लोपस्य उदाहरणम् उच्यते। दिवु क्रीडादिषु इति धातोः वकारः वर्तते, वलिपरे तस्य लोपो भवति। उदाहरणं वदामः, क्वसुश्च इति क्वसु प्रत्ययो वर्तते लिटः प्रत्याम्नायेन छन्दसि, एतत् छन्दसि एव उच्यते। 32107 क्वसु प्रत्ययः। क्वसु मध्ये ककारः इत्तु भवति, वस् शिष्यते। दिवि धातोः लिटि, दिव् लिटि इति लिट् इति स्थिते द्वित्व, दिव् प्रत्ययः वस्, लिटः आदेशे वस्। अत्र दिव् इति प्रथमम् अभ्यासः, हलादिशेषः दि भवति। दिव् वस् इति स्थिते अत्र धातोः अन्त्य दिव् इत्यस्य अन्त्ये वकारात् परे वस् इति प्रत्ययः कृतः, वस् इति वलादिः। तेन अत्र धातौ वकारस्य लोपो भवति। तेन दि वस् इति रूपं भवति। दिस् इस् प्रातिपदिकम्। क्वसु प्रत्यये अत्र उकारो वर्तते, तद् इत्। तेन एतत् उगित् प्रत्ययः भवति। उगिदचां सर्वनामस्थाने अधातोः इति 7270 सूत्रात् अत्र नुमागमो भवति। दिदिवस् इति शब्दस्य नुमागमः। नुम् मित् इति कृत्वा अचो अन्त्यादि परः भवति। सो दि व न स् सर्वनामस्थाने च असम्बुद्धौ इति 648 सूत्रेण अत्र न उपधायाः दीर्घः दिदिवानस् इति। हल्न्याभ्यो दीर्घात् श्रुतिसि अपृक्तं हल् इति वक्ष्यमाणेन 66 सूत्रात् सुप्रत्ययस्य लोपो भवति। तेन किं भवति? दिवान् इति रूपं भवति। अत्र सुप्रत्ययः लोपः कृतः, दिवान्स् इति शिष्यते। अत्र नकारः सकारः संयोगाक्षरं वर्तते अन्ते पदस्य अन्ते, तेन संयोगान्तस्य लोपः इति अन्त्यसकारस्य लोपो भवति। दिदिवान् इति। दिदिवान् इति प्रथमा विभक्तौ एकवचनं, दिदिवांसौ दिदिवांसः इति प्रथमा विभक्तौ त्रीणि रूपाणि। एवमेव अन्यत् उदाहरणं दीयते अत्र। जीव इति धातुः, जीव प्राणधारणे।
तस्मात् उणादिसूत्रेण जीवे रदानुक् इति उणादिसूत्रं जीवधातोः रदानुक् इति प्रत्ययः भवति। रदानुक् इति प्रत्ययः जीव प्लस् रदानु अन्त्यस्य ककारस्य इत् भवति जीव रदानु। अत्र रदानु इति मध्ये रेफः वर्तते तद् वल्। सो अत्र धातोः जीव इत्यस्य वकारस्य लोपः भवति जीरदानु इति रूपं भवति। अत्र अर्थः न स्पष्टः। सेकेंड एग्जाम्पल धातोः वकारस्य लोपस्य उदाहरणं श्रिवु धातुः श्रिव गतिशोषणयोः अस्य धातोः औणादिकसूत्रेण मनिन् इति प्रत्ययः। उदाहरणे आङ् पूर्वक श्रिव स्वीकुर्मः। आश्रिव प्लस मन् आश्रिव मन् इति रूपं प्रातिपदिकं। प्रथमपुरुष एकवचने अत्र आश्रेवमाणम् इति रूपं भवति। अत्र वकारस्य लोपः मकारः वर्तते प्रत्यये तद् वल्। अत्र धातौ वकारः वर्तते वकारस्य लोपः भवति। उणादयो बहुलमिति वचनात् अत्र शूड् इति ऊट् भवितुमर्हति, किन्तु उणादयो बहुलमिति सूत्रेण ऊट् न भवति। अत्र तेन किं भवति अन्तिमं रूपम् आश्रिविचस्य गुणे आश्रेव भवति। आश्रेवमानम् इति रूपं भवति। नौ other udaharanās we will take up. For example, धातौ यकारस्य लोपः ऊयी तन्तुसन्ताने इति धातुः द्वितीयाक्षरं यकारः। तस्मात् कता प्रत्ययः कता मध्ये ता शिष्यते तद् वलादि। सो अत्र धातौ यकारः वर्तते तस्य लोपः भवति ऊतम् इति रूपं भवति। एवमेव यकारादि उदाहरणं क्नूयी शब्दे इति धातुः क्नूयी प्लस् कता अत्रापि यकारस्य लोपः धातौ क्नूतम् इति रूपम्। नौ प्रत्ययस्य यकारस्य लोपस्य उदाहरणं दीयते। गोधाया ढक् इति अस्माभिः पठितमस्ति 4.1.29। गोधायाः अपत्यम् इत्यर्थे गोधा शब्दात् ढक् प्रत्ययो भवति। ढक् नाम ढकार रेफ ककारः इत् ढकारस्य एयादेशः तस्मात् रेफः वर्तते एयर् इति प्रत्ययस्य रूपं भवति। तेन अत्र गोधा शब्दात् एयर् इति प्रत्ययः। अत्र प्रत्यये एयर् इति वर्तते। अत्र रेफात् पूर्वं यकारः वर्तते। सो यकारस्य लोपो भवति गोधेर् इति भवति। गोधेरः इति अन्तिमं रूपं भवति। गोधेरः इत्युक्ते नाम गोधा इत्युक्ते a protective fence on the left arm to prevent injury from the bowstring. Archers, when they aim bow, sometimes the string will touch the left arm and make injuries. To protect the left arm from the injuries, they wear a protective fence, mostly with skin,
सो गोधेरः इति अन्तिमं रूपं यद् प्राप्तुम् अस्माभिः तद् प्रोटेक्टर् इत्यर्थे भवति, गार्डियन् इत्यर्थे भवति। अनदर् एक्साम्पल् आफ् प्रत्ययस्य यकारस्य लोपः पचेरन् इति, तस्य प्रक्रियां पश्यामः। पच पाके इति धातुः, आत्मनेपदं विधिलिङ्ग रूपं तस्य प्रक्रियां पश्यामः। पच् प्लस् विकरणप्रत्ययः अ, सीयुट् इति आगमः, विधिलिङ्ग् मध्ये सीयुट्, तस्मात् झ इति तिङ् प्रत्ययः। पच सीयु झ, चस्य रन् इति रन् आदेशः, पच सीयु रन्। अत्र विधिलिङ्ग् मध्ये सलोपो अनन्त्यस्य इति सूत्रेण सकारस्य लोपः। पच प्लस् सीय, सीय मध्ये सकारस्य लोपः ईय भवति। पच प्लस् ईय पचेय भवति। पचेय तस्मात् रन्। अत्र रन् इति रेफः वर्तते, तद् वल्। सो पचेय, अत्र प्रत्यये यकारः यत् वर्तते तद् वल् पूर्वं वर्तते, तस्य लोपः भवति, पचेरन् इति रूपम्। एवमेव यज् धातुः, यज देवपूजायामिति आत्मनेपदी धातुः, तस्मादपि यजेरन्, यजेय रन् इति स्थिते यकारस्य लोपः यजेरन्। अनन्तरं धातोः वकारलोपस्य उदाहरणं दीयते। धातोः वकारस्य लोपस्य उदाहरणं पूर्वमेव दत्तं, जीरदानु आश्रेमणम् इति। नौ लेट् अस् कन्सिडर् सम् कौण्टर् एक्साम्पल्स्। वलि इति किमर्थम् उक्तं? तत्र सूत्रे लोपो व्योर् वलि इत्युक्तं। यद् वलादि परं न भवति तत्र एतत् कार्यं न भविष्यति। उदाहरणम् ऊय इति धातुः, पूर्वमुक्तम् ऊयी तन्तुसन्ताने, ऊय इति, तस्मात् कर्मणि प्रयोगः। ऊय सार्वधातुके यक् इति सूत्रेण ऊय प्लस् यक्, एतद् यक् भावकर्मणोः भवति इति कृत्वा ऊय यक् प्लस् ते, कर्मणि यक् प्रत्ययः। अत्र वलि यकारः न इति धातोः यकारस्य लोपो न भवति। अत्र यक् इति प्रत्ययः, अत्र या इति वलादि मध्ये नास्ति। यकारः इट् हेस् बीन् एक्सेप्टेड् फ्रम् वल्, सो अत्र यकारस्य लोपो न भवति। धातौ यकारस्य लोपो न भवति। ऊय य इति ऊय इति भवति, ऊयते इति अन्तिमं रूपम्। एवमेव क्नूयि शब्दे इति धातोः यकि प्रत्यये परे क्नूयते इति क्नूयि धातोः यकारस्य लोपः न भवति। नौ अत्र सूत्रे लोपो व्योर् वलि इत्युक्तम्। अत्र लोपशब्दस्य प्रथमम् उक्तं, पूर्वमेव उक्तम्। इट् कुड हैव बीन सेड व्योर् वलि लोपः इति। लोपः व्योः भवति किल, तेन व्योर् वलि लोपः इति सूत्रं कर्तुं शक्यते। बट इंस्टेड ऑफ दैट लोप इति शब्दस्य ग्रहणं पूर्वमेव कृतं। तेन किं सूच्यते अत्र? अनन्तरसूत्रं वेरप्रुक्तस्य इति वि इत्यस्य लोपः इति उच्यते अनन्तरसूत्रे। नाम अत्र
लोपग्रहणं पूर्वमेव कृतमिति कारणेन विलोपात् पूर्वमेव वलिलोपः भवति इति सूच्यते। अत्र उदाहरणं कस्य? विलोपात् पूर्वं वलिलोपः। कण्डूयतेः क्विप् धातुः, धातुः कण्डूयते, कण्ड्वादिगणे वर्तते। कण्डूयतेः क्विप्, कण्डू नाम कण्डून गात्र विघर्षणे, स्क्रैचिंग द स्किन इत्यर्थः। कण्डूय इति धातुः, कण्डूय प्लस क्विप्। प्रथमं कण्डूय इत्यत्र वलिपरे लोपः क्रियते। अत्र वल् कुत्र अस्ति? क्विप् इति अत्र ककारः वल्, वकारोपि वल्। कण्डू प्लस क्विप्। अनन्तरं वेर् अनुपुक्तस्य इति कमिङ्ग् सूत्रेण अत्र वि इत्यस्य लोपः। क्विप् मध्ये वेर् अपृक्तस्य इति सूत्रेण वि इत्यस्य लोपो भवति। तस्मात् पूर्वमेव क्विप् मध्ये ककारः पकारस्य द्वयोरपि लोपो भवति। सो सर्वलोपी प्रत्ययः। देन् कण्डू एव शिष्यते, कण्डूः इत्यर्थः। कण्डूः नाम दि फीलिङ्ग् आफ् इच्चिङ्ग् फीलिङ्ग्। एवमेव लोलूयते इति धातोः क्विपि। प्रथमं यकारस्य लोपः, अनन्तरं क्विपः सर्वलोपित्वं। तेन लोलूः इति रूपं भवति। Another point is to be noted here. There are some dhatus like vrascha, vakara refa. Atra रेफः वल्मध्ये अस्ति, पूर्वं वकारः वर्तते। अत्र वकारस्य लोपो भवति वा? न भवति। किमर्थं न भवति? व्रश्च इति उपदेशः, उपदेशसामर्थ्यात् अत्र उपदेशे किं व्रश्च इति वकारस्य लोपः न भवति एव। Now let us go to the next sutra. 6.1.67. वेर अपृक्तस्य लोपः इति अनुवर्तते. What is this वेह means वि इत्यस्य, अपृक्तस्य इति तस्य विशेषणम्. What is अपृक्तः? अपृक्तो नाम अपृक्त एकाल प्रत्ययः इति अपृक्त संज्ञा सूत्रम्. एकाल प्रत्ययः, a pratyaya containing only one letter is called apurukta pratyayah. So here vi shabdat pibadayah, here vi is taken. We are taking by this shabda vi kvip ityadi anubandhan visarjya kvip ityadi pratyayah svikriyante. Now वेहे अपृक्तस्य लोपो भवति इति सूत्रस्य अर्थः. उदाहरणम् उच्यते. We have studied in third chapter 3-87 क्विप् विधान सूत्राणि we have studied. तत्र एकं सूत्रम् उदाहरणत्वेन स्वीक्रियते. ब्रह्म भ्रूण वृत्रेषु क्विप् इति सूत्रम्. कर्मणि हन् इति अनुवर्तते. दट् मीन्स् ब्रह्म इति कर्म, हन् इति धातुः, तस्मात् क्विप्
इति प्रत्ययः। ब्रह्म हन् प्लस् क्विप्, क्विप् सर्वलोपि प्रत्ययः। वेरपुक्तस्य इति सूत्रेण वि इत्यस्य लोपः, ककारस्य लशक्वदद्धिते इति तस्य लोपः, हलन्त्यमिति पकारस्य लोपः। एषः सर्वलोपी प्रत्ययः। तेन ब्रह्महन् इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः। अत्र शौच इति वक्ष्यमाण 6-4-13 सूत्रेण दीर्घो भवति, ब्रह्महान् इति भवति। ब्रह्महान् प्लस् स् वित् वक्ष्यमाण 68 सूत्रे हल्ज्ञाभ्यो दीर्घात् सुतिसि अपृक्तं हल् इति सूत्रेण अत्र सु इत्यस्य लोपः, प्रथमा विभक्ति एकवचन प्रत्ययस्य लोपः। तेन किं भवति? ब्रह्महान्स् ब्रह्महान् इति भवति। अत्र ब्रह्महान् इत्यत्र नलोपः प्रातिपदिकान्तस्य इति सूत्रेण ब्रह्महा इति भवति। ब्रह्महा मीन्स् ब्राह्मणस्य हत्यां करोति इत्यर्थः। अन्यद् उदाहरणं स्वीक्रियते। पुरुषो अनुदके क्विन्। अत्र क्विन् मध्ये नकारस्य लोपः, वि इति वेरपुक्तस्य इति प्रकृतसूत्रेण लोपः। तेन अनुदके स्पृश, बट दैट मीन्स उदक शब्दः कर्मत्वेन न स्वीक्रियते। तर्हि अनुदके कर्मणि स्पृशः क्विन् प्रत्ययः। क्विन् प्रत्ययस्य कुः इति कुत्वं। तेन घृतस्पृश् इति स्थिते घृतस्पृक् इति भवति। घृतं स्पृश्यति इत्यर्थः। यु टचेस् दि घी इत्यर्थः। एवं अदर् उदाहरणास् भजेन्विः इति अस्माभिः पूर्वं पठितं 3-62 अर्धभाज्। अत्र अर्धभज् इति तस्मात् न्विः प्रत्ययः। अत्र एतदपि स्वरलोपी। अर्धभाज् इति हलश्च इति दीर्घः अर्धभाज्, चोः कुः अर्धभाग् इति भवति। चर्त्वेन अर्धभाक् भवति। अर्धं भजते इत्यर्थः। अर्धं सेवते, he takes the अर्धभाग। पादभाक् एवमेव प्रक्रिया भवति। पाद मीन्स 1/4 portion। तुरीयभाक्, तुरीय also means 1/4 portion। then अपृक्तस्य इति किम्? अपृक्तस्य लोपो भवति। वि अपृक्तः अस्ति चेदेव लोपो भवति। यदि वि इति अपृक्तः नास्ति तस्य लोपः न भवति। उदाहरणं वृद्रुभ्यां विन् इति सूत्रं। वृ इति वृवर्णे धातुः, द्रुगतौ इति धातुः, तस्मात् विन् प्रत्ययः। द्रु प्लस् विन्, द्रु इत्यस्य गुणः दर् प्लस् वि, नकारः इति भवति, हलञ्चमिति दर्वि इति भवति। अत्र वि इति प्रत्ययस्य लोपः न भवति। किमर्थम्? एतद् एकाल् नास्ति,
वि इति वकार इकार द्वयस्य संयोजनं. सो अपृक्तः नास्ति इति कृत्वा वि इत्यस्य लोपः न भवति. एवमेव अनदर एग्जाम्पल कृ गृ श्रु श्रु जागृ भ्यः क्विः इति सूत्रम्. अत्र क्वि नाम ककारः इत्तु भवति, इकारः वि वि इति शिष्यते. वि इत्यस्य अपृक्तः नास्ति इति कृत्वा तस्य लोपो न भवति. दिस इज वी विल टेक वन धातु फ्रॉम दिस जागृ. जागृ प्लस वि जागृविः. अस्य वि इत्यस्य लोपो न भवति. तद अपृक्तः नास्ति इति कृत्वा जागृविः. Now let us go to the next sutra. हल्ज्ञाभ्यो दीर्घात् सुतिसि अपृक्तं हल लोपः इति वर्तते. हल्ज्ञाभ्यो हल नी आप्भ्यः इति सन्धि विभागः. दीर्घात् सुतिसि इति सुतिसि प्रत्ययत्रयम्. अत्र सुतिसि मध्ये अपृक्तं हल तस्य लोपः भवति इत्यर्थः. हलन्ताद् शब्दात् न्यन्ताद् शब्दात् न्यन्ताद् दीर्घात् आबन्ताच्च दीर्घात् परं सुतिसि इति एतद् अपृक्तं हल लुप्यते. व्हाट इज दिस सु? सु इज प्रथमा विभक्ति एकवचनं. स्वौजसमौच्यस्तस्मात् सु. ति इति तिप्तश्च सिप्तस्त तिङ् मध्ये प्रथम प्रत्ययः ति. सि इति तिङ् तिप् अनन्तरं सिच् वर्तते. तृतीय चतुर्थः सिच् थस् था इति. सिच् मध्ये यद् सी वर्तते, सिप् मध्ये यत् सी वर्तते तत् स्वीक्रियते. अत्र उदाहरणानि उच्यन्ते. हलन्तात् उदाहरणं. हलन्तात् सुलोपस्य उदाहरणं. राजन् शब्दं स्वीकुर्मः. तस्य प्रथमा विभक्ति एकवचनं स्वीकुर्मः. राजन् एतद् नकारान्त प्रातिपदिकं. राजन् प्रथमा विभक्ति एकवचने राजन् प्लस सु. तत्र अपृक्त प्रत्ययः स इति. राजन् स. एवं स्थिते सर्वनामस्थाने च असम्बुद्धौ इति सूत्रेण नकार उपधायाः दीर्घः राजान् भवति. राजान् प्लस सु. राजान् इति हलन्तम् इति कृत्वा तस्मात् अपृक्तहलः सु इत्यस्य लोपः भवति. राजान् इति शिष्यते. राजान् इति प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रेण तस्य पदत्वं भवति. पदत्वेन पदकार्याणि भवन्ति. न लोपः प्रातिपदिकान्तस्य इति नकारलोपो भवति. राजा इति रूपं प्रथमा विभक्ति एकवचने. राजा राजानौ राजानः. एवमेव तक्षन् शब्दः. तक्षन् मीन्स कार्पेंटर. तक्षन् नकारान्त प्रातिपदिकं. तक्षन् तस्मात् सु. एवमेव प्रक्रिया भवति. यथा पूर्वं तक्षा इति रूपं भवति. तक्षन् प्लस सु तक्षान् प्लस सु तक्षान् तक्षा. तृतीयम् उदाहरणम् उखास्रत् इति उदाहरणम्. अन्तिमम् उखास्रंस् इति शब्दः. तस्मात् क्विप् प्रत्ययः. उखास्रंस् इत्युक्ते उखया स्रंस्यति इति. स्रंसते इति. दट् मीन्स् उखा मीन्स् दि फ्रैयिङ्ग् पेन् इस् काल्ड् उखा. उखया it has slipped from the frying pan इत्यर्थः. एवं
उखा स्रंस तस्मात् प्रथमा विभक्ति एकवचन प्रत्ययः स इत्यस्य लोपः भवति। तेन बिकास् दिस् इस् उखा स्रंस् इति हलन्तम् इति कृत्वा तेन किं भवति उखा स्रंस् इति शिष्यते। अत्र उखा स्रंस् मध्ये अन्तिमं नकार सकार संयोगाक्षरं सो संयोगान्तस्य लोपः इति अत्र उखा स्रंस् मध्ये सकारस्य लोपः भवति। देन् इट् बिकम्स् उखा स्रन् इति भवति। न लोपः प्रातिपदिकान्तस्य इति उखास्रा इति भवति। अत्र उखास्र शब्दः ह्रस्वान्तशब्दः तस्मात् क्विप् कृतं। दिस् इस् क्विप् इस् पित् आफ् कृत् ह्रस्वस्य पिति कृति तुक् इति कमिङ्ग् सूत्रेण तुगागमो भवति। उखास्रत् इति अन्तिमं रूपं भवति। Now let us go to another example of the same kind. Parnadhvams. Parnat dhvamsate icharthe. It slips from the leaf. Icharthe parnadhvams shabdah. Tasmat prathama vibhakti ekavachana pratyayah s. Tasya lopah. Then parnadhvan s iti bhavati. एवं अत्र संयोगान्तस्य लोपः भवति। सो पर्णध्वन्स् इति स्थिते अन्तिम अक्षरस्य सकारस्य लोपः पर्णध्वन् इति शिष्टरूपं। तेन् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः पर्णध्व। तस्मात् यथा पूर्वं तुगागमः ह्रस्वस्य पिति कृति तुक् इति पर्णध्वत् इति रूपं। Now let us take up examples of न्यन्ता. न्यन्ता here ञी इत्युक्ते ग्नीप् ग्नीष् ग्नीन् इति त्रयः प्रत्ययाः स्वीक्रियन्ते। कुमारी इस् ञीबन्तः। सो कुमारी शब्दं स्वीकुर्मः उदाहरणत्वेन। कुमारी प्लस सु प्रथमा विभक्ति एकवचन प्रत्ययं सु इत्यस्य लोपः कुमारी भवति। कुमारी कुमार्यौ कुमार्यः। एवमेव गौरी इति ञन्तशब्दः तस्मादपि सु इत्यस्य लोपः गौरी। गौरी मीन्स् पार्वती। कुमारी मीन्स् कन्या अनमैरिड गर्ल। शार्ङ्गरवी एतदपि ञन्तम्। आबन्तात् उदाहरणं स्वीक्रियते। आबन्तात् खट्वा इति आबन्त स्त्रीलिङ्गप्रत्ययः तस्मादपि सु इति प्रथमा विभक्ति एकवचनस्य लोपः भवति। खट्वा इति प्रथमा विभक्ति एकवचनरूपं। बहुराजा बहुराजा इति आबन्तः। नाम कथम् आबन्तः? आबन्तेन कः अर्थः भवति? यस्याः स्त्रियः बहुराजानः वर्तन्ते सः सा इत्यर्थः। बहुराजा एतदपि आबन्तः तस्मात् प्रथमा विभक्ति एकवचन प्रत्ययः लुप्यते। बहुराजा इति रूपम्। कारीसगन्ध्या एतदपि आबन्तः तस्मात् सुलोपः। हलन्तादेव तिलोपः सिलोपश्च भवन्ति। तत्र तिलोपस्य उदाहरणं क्रियते। ति इति तिङ् प्रत्ययेषु प्रथमं धातुषु एव भवति। सो भ्रुञ् इति धातुं स्वीकुर्मः उदाहरणत्वेन। भ्रुञ् धारण पोषणयोः जुहोत्यादिगणे वर्तते। धातोः लङ्लकाररूपं प्रथमपुरुष एकवचनं स्वीक्रियते। अडागमः आ भ्रु भ्रु जुहोत्यादिगणः श्लौ इति द्वित्वं भवति। अभ्रु भ्रू प्लस् त इति
तिङः इतश्च इति सूत्रेण त भ्रूयाम् इत् इति 7476 सूत्रेण अभ्यासस्य इत्वं भवति. सो हियर अभिभृत् इति स्थिते अभुभृत् इति स्थिते अभ्यासस्य इत्वम् अभिभृत् इति भवति. अभ्यासस्य पुनः जस्त्वम् अभि भवति. अभिभृत् भ्रू इति तस्य गुणः भवति. अभिभर्त् त इति अत्र त इत्यस्य लोपः. अभिभर् ऋत्वस्य विसर्गः. अभिभः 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 भवान् भवान् भृतवान् इत्यर्थः. अनदर एग्जाम्पल ऑफ दिस जागृ उदाहरणं. जागृ धातुः निद्राक्षये तस्मात् लङ् प्रथमपुरुषे एकवचनम्. अडागमः अजागृ अदादिगणे वर्तते विकरणस्य लोपः. अजागृत् जाग्रो अविचिन्नलिङ्सु इति सूत्रेण 7385 सूत्रेण अत्र तु इत्यस्य लोपः गुणः भवति. अत्र एतेन सूत्रेण जाग्रो अविचिन्नलिङ्सु इति सूत्रेण गुणः भवति. अथवा एतद् सूत्रं नास्ति चेत् अत्र जागृशब्दात् ऋकारत्वेन अत्र लोपकरणेन जागृ प्लस् इत् इति स्थिते अत्र गुणः न भवेत्. तेन सूत्रेण गुणः भवति. तेन किं भवति? अजागृत् इति स्थिते अत्र अजागर् इति रूपं भवति. अत्र गृ इत्यस्य गुणः अजागर्त्. अत्र ति लोपः त लोपः अजागर् इति रूपं भवति. अजागर् भवान् लङ् प्रथमपुरुष एकवचन रूपं. नौ सिलोपस्य उदाहरणं. भिद् विदारणे इति धातुं स्वीकुर्मः. तस्मात् लङ् प्रथमपुरुष एकवचनम्. अभि न एतद् भिद् धातुः स्नं विकरणे वर्तते. अभि न द स. अत्र दश्च इति 8275 सूत्रेण अत्र दकारस्य ऋत्वं भवति. अभिनर्स् इति उत्वं भवति. सुलोपः भवति. न उत्वस्य आवश्यकता नास्ति. सुलोपः भवति. अभिनर् इति भवति. ऋत्वस्य विसर्गः अभिनः. अभिनः अत्र. छिद् द्वैधीकरणे एवमेव छिद् धातोः अच्छिनः अत्र. अच्छिनः इति रूपं. देन् हल्ज्ञाभ्यः इत्युक्तं. किमर्थं हल्ज्ञाभ्यः इत्युक्तम्? अत्र ग्रामं नयति इत्यर्थे सत्सूदिषु इत्यादि सूत्रेण क्विप् भवति. अत्र ग्राम प्लस् नि नयति इत्यर्थे ग्रामनि. तस्मात् क्विप्. क्विप् सर्वलोपि. सो ग्रामनि इति भवति. रेफात् परं वर्तते इति नत्वं भवति. ग्रामणि. तस्मात् प्रथमा विभक्ति एकवचने सु. ग्रामणीसु. एवं स्थिते अत्र सुलोपः न भवति. किमर्थं न भवति सुलोपः अत्र इत्युक्ते एतद् हलन्तं नास्ति. आबन्तं नास्ति. ज्ञन्तं नास्ति. ग्रामणी इति ईकारान्तः. सो सुलोपस्य प्रसक्तिर्नास्ति. सो ग्रामणीः इति रूपं भवति. सेनानीः एतदपि सेनां नयति इत्यर्थे सेनानी ईकारान्त शब्दः
तस्मादपि सु लोपः न भवति। सु इत्यस्य ऋत्वं विसर्गः विसर्गश्च सेनानीः। दीर्घादितुक्तं दीर्घादिति किमर्थम् उक्तं? निष्कौशाम्बी इति प्रादिसमासं स्वीकुर्मः। निष्क्रान्तः कौशाम्ब्याः इति अर्थे प्रादिसमासः। तस्मात् सु अत्र सु इत्यस्य लोपः न भवति। किमर्थम्? अत्र निष्कौशाम्बी इति दीर्घो भवति। अत्र किं कार्यं भवति? निष्कौशाम्बी इति समासकरण अनन्तरं गोस्त्रियोरुपसर्जनस्य इति ह्रस्वः भवति। निष्कौशाम्बी निष्कौशाम्बी तस्मात् सि, सो निष्कौशाम्बिः इति भवति। ह्रस्वान्तात् सुलोपः न भवति। तेन निष्कौशाम्बी प्लस् सु निष्कौशाम्बिः। एवमेव अतिघट्वा इति समासः प्रादिसमासः। अत्यादयो क्रान्ताद्यर्थे द्वितीयया इति सूत्रेण अतिघट्वा प्लस् सु इति स्थिते अत्रापि सुलोपः न भवति। किमर्थं? दीर्घात्। अतिघट्वा प्लस् सु इति स्थिते अत्र गोस्त्रियोरुपसर्जनस्य इति ह्रस्वः भवति। सो अतिघट्वशब्दात् सुलोपो न भवति। अतिघट्वः इति रूपं भवति। देन् सुतिसि इति किमर्थम् उक्तं? बिद् धातोः लुङ् लकारे प्रथमपुरुष एकवचने अडागमः बिद् सिच्चि प्लस् ईत्। अत्र बिद् इत्यस्य अनन्तरं एतद् हलन्तशब्दः एव, तस्मात् सिच् वर्तते। सिचः सकारस्य। सो सिचः सकारस्य लोपः न उक्तः, सूतिसि इति उक्तम्। अत्र सूतिसि इत्युक्ते अत्र सि इति तिङ्सु यद् उक्तं मध्यमपुरुष एकवचने तदुक्तं। सिच् सम्बन्धी स न उक्तः। तदर्थम् अत्र सु इत्यस्य लोपः न भवति। अभैत् सी इति रूपं भवति। वित् दिस् विल् कम् टु दि एण्ड् आफ् दिस् लेसन् टुडे। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः।